अस्मादृशः सामान्यः एतादृशां परिषदि समाहूतः इत्युक्ते एतदपि मम महत् भागधेयं मन्ये। विशिष्य संस्कृत परिषत् संस्थायाः निदेशकेभ्यः नीलकण्ठमहाभागेभ्यः तथैव सुहृद्वरेभ्यः श्री सुब्रह्मण्यमहाभागेभ्यः तथा संस्थायाः इतरेभ्यः आदौ मम कृतज्ञताञ्जलिं समर्पयामि। अद्य यथाशक्ति यथामति यथा कालञ्च अनुवादविषये अहं किञ्चिदिव भवतां पुरस्तात् उपस्थापयितुम् इच्छामि। संस्कृतक्षेत्रस्य तथा अनुवादस्य च कः सम्बन्धः, अनुवादः कीदृशः, तथैव अनुवादेन संस्कृतक्षेत्रस्य को लाभः इत्यादि विषयान् अहं स्प्रष्टुम् इच्छामि। अनुवादः इति तु अत्यन्तं प्राचीनः विषयः एव। विशेषतया आधुनिककाले अस्य महत्त्वं बहु वर्तते एव। संस्कृतस्य अनुवादस्य च सम्बन्धः कदारभ्य वर्तते इति चेत् अन्यासां भाषाणाम् अपेक्षया संस्कृतस्य अनुवादस्य च सम्बन्धः तथा बहु गरिष्ठः नास्ति इति वक्तुमेव शक्यते। तत्र कारणं संस्कृतभाषा अत्यन्तं प्राचीनभाषा। बहुभिः प्रथमभाषात्वेन संस्कृतस्य मान्यता दत्ता वर्तते। अतः अनुवादस्य अनिवार्यता संस्कृतभाषायां नापतिता आदिमकाले। अतः अनुवादः इति इदानीं या प्रक्रिया वर्तते तादृशी प्रक्रिया संस्कृते प्राचीनकाले नासीत् इत्येव वक्तव्यम्। तथापि अनुवादशब्दः अत्यन्तं प्राचीनः। अनुवादशब्दः एव संस्कृतभाषायाः अनुवादस्य च सम्बन्धं चारित्र्यं च बोधयति। अनु इति उपसर्गः, वद् इति धातुः, अनुवादशब्दस्य अयम् अर्थः उक्तस्य पुनः कथनम् इति सामान्यार्थः। अनुसृत्य कथनम् इति वयं स्वीकर्तुं शक्नुमः। अतः अनुसृत्य कथनं किम् अनुसृत्य कथनं? कथनं नाम मौखिक वाक् प्रयोगः। अतः एतत् लेखनरूपेण अनुवादः संस्कृते नासीत्। आदौ तावत् कथनरूपेण एव आसीत्। गुरुः वेदमन्त्रान् वदति स्म, उच्चारयति स्म, तत् श्रुत्वा शिष्यः तथैव अनुवदति स्म। एतदेव अनुवादः इति नाम्ना उक्तः आसीत्। अस्माकं साहित्यपरम्परां यदि वयम् अवलोकयामः, रामायणमपि मौखिकरूपेण एव प्रसृता आसीत्। तस्य अनुवादस्य आवश्यकता तदानीन्तनकाले नासीत्। महाभारतात् आरभ्य वयं लेखनस्य वैविध्यं वैशिष्ट्यं च संस्कृतभाषायां पश्यामः। अतः संस्कृते अनुवादस्य इत्युक्ते साहित्यस्य लेखनरूप अनुवादस्य आरम्भः महाभारतात् परमेव समारब्धः इति वयम् ऊहां कर्तुं शक्नुमः। अतः अनुवादः द्विप्रकारकः, मौखिकः अनन्तरं लेखनरूपश्च इति अस्माभिः स्वीकरणीयः। मौखिक अनुवादः इदानीम् आशु अनुवादरूपेण एक्स्टेम्पर् ट्रान्स्लेशन् इति नाम्ना अपि इदानीं व्यवहारे दृश्यते। कदाचित् केचन महान्तः अन्यया भाषया वदन्ति चेत् तस्य अनुवादं स्थानिकभाषासु कुर्वन्ति। राजकीयजनानां सभासु वा अन्यत्र च एतादृश अनुवादप्रक्रिया वर्तते। तथैव विविधस्तरेषु वर्तते। इत्युक्ते अस्मद्देशस्य प्रधानमन्त्रिणः तादृशाः मन्त्रिणः विदेशं गच्छन्ति चेत् तत्र अनुवादकः कश्चन भवति। सः तेषां भाषायाम् अनुवादं करोति। एतद् झटिति आशु अनुवादः, मौखिक अनुवादः। मौखिक अनुवादः तु दीर्घकालिकः न भवति। इत्युक्ते तस्य आयुः अल्पं भवति। अतः
लेखनविषये एव अस्माकं दृष्टिः प्रसारणीया अस्ति। संस्कृतभाषया अनुवादस्य आवश्यकता का इति विषये गभीरतया चिन्तनीयं वर्तते। यतोहि इदानीम् अयं कालः अनुवादस्य महान् प्रपञ्चः समृद्धः वर्तते। प्रपञ्चे सर्वत्र अनुवादेन विना किमपि न चलति, तादृशी स्थितिः वर्तते। सर्वत्र प्रिंट मीडिया भवतु अथवा इलेक्ट्रानिक मीडिया भवतु, सोशल मीडिया भवतु, सर्वत्र अनुवादस्य महान् आदरः वर्तते एव। अतः संस्कृतेन अनुवादस्य अपेक्षा का अस्ति इति विषये वयं किञ्चिदिव दृष्टिं सारयामः। संस्कृतेन अनुवादः पूर्वकाले नासीत् वा इत्युक्ते सुलभतया वयं ज्ञातुं शक्नुमः। संस्कृतनाटकानि अवलोकयामः चेत् तत्र प्राकृतभाषया कतिपयपात्राणां सम्भाषणानि दृश्यन्ते। स्त्रीपात्राणां तथैव सामान्य लघुपात्राणां च सम्भाषणं प्राकृतभाषया भवति स्म। जनाः च अवगच्छन्ति स्म। तदा प्राकृतभाषा जनभाषा आसीत्, जनाः अवगच्छन्ति स्म। कालान्तरे प्राकृतभाषायाः अपि अवनतिः सञ्जाता। अतः प्राकृतभाषां नावगच्छन्ति, प्रयोक्तुमपि कष्टम् अनुभवन्ति नटाः इति कारणात् तत्र संस्कृतेन अनुवादम् आरब्धवन्तः। छाया इति नाम्ना तस्य अनुवादस्य आरम्भः अभवत् इति ज्येष्ठाः आमनन्ति। छाया एव संस्कृतभाषायाम् अथवा संस्कृतभाषया अनुवादस्य आरम्भः इति वक्तुं शक्नुमः। तथैव पैशाचभाषातः बृहत्कथादीनाम् अनुवादः अपि संस्कृतभाषया अभवत् इत्यपि ज्येष्ठाः वदन्ति। एवं संस्कृतभाषया अनुवादः अल्पप्रमाणेन पूर्वकालादपि वर्तते इति वयम् अङ्गीकर्तुं शक्नुमः। इदानीन्तनकाले संस्कृतभाषया अनुवादस्य अत्यन्तम् आवश्यकता वर्तते। अतः संस्कृतज्ञैः सर्वैः अस्मिन् विषये महान् प्रयासः, महत् चिन्तनं च करणीयं, महान् सङ्कल्पश्च विधेयः वर्तते। अतः तत्सम्बद्धान् कतिपय अंशान् अहं भवतां पुरस्तात् उपस्थापयामि। एतत्तु उपदेशः नास्ति, केवलं स्मरणमेव, भवन्तः सर्वे जानन्त्येव। भवादृशानां पुरस्तात् मम विचारस्य उपस्थापनं केवलं निवेदनमात्रमेव। अतः भवन्तः दयालवः भूत्वा मद्वचनानि श्रुत्वा दोषानपि परिहरन्तः भवन्तः माम् अनुगृह्णन्तु इति पुनरपि विद्वज्जनान् प्रार्थये। किमर्थं संस्कृतेन अनुवादः इत्युक्ते, पूर्वं प्रादेशिक भाषाणां चरित्रम् अवलोकयामः चेत्, भारतीयभाषाणां तेलुगु, कन्नड अथवा अन्यभाषा भारतीयभाषाणाम् आदौ तावत् संस्कृतादेव अनुवादाः प्रवृत्ताः। तेलुगु भाषया महाभारतस्य अनुवादः आरब्धः। वस्तुतः सः अनुवादः श्लोकशः अनुवादः नास्ति। तथापि तस्य लेखनस्य प्रेरणा, कथा, शैली, अनन्तरं सम्भाषणविधानम् इत्यादिकं सर्वमपि संस्कृतादेव प्रेरितम् अस्ति इति कारणात् वयम् अनुवादकोटौ स्वीकुर्मः। यतोहि तस्य ग्रन्थस्य आधारः संस्कृतं, संस्कृतभाषायां विद्यमानमहाभारतम्। अतः एवं कन्नडादिभाषासु अपि तथैव वर्तते। रामायणस्य अनुवादः वा अथवा महाभारतस्य अनुवादः वा तस्यां भाषायां प्रथमग्रन्थः भवति। एतत् भारतस्य प्रादेशिकभाषाणां स्वरूपम्। तमिळ्भाषायां कम्बरामायणम् अस्ति। वाल्मीकिरामायणस्य सम्पूर्ण अनुवादः यद्यपि नास्ति, किन्तु रामायणस्य अनुग्रहवशात् अथवा प्रेरणावशात् एव रचितः ग्रन्थः। अतः एव ते किं कृतवन्तः, पद्यरूपेण निर्माणं कृतवन्तः। यतोहि संस्कृतभाषायां श्लोकरूपेण ग्रन्थाः वर्तन्ते। अतः ते सर्वे अपि पद्यरूपेण रचनाम् आरब्धवन्तः। ततः पश्चादपि तेन प्रेरिताः बहवः बहुविधकाव्यानाम् अनुवादं कृतवन्तः। तद् अस्माकं पुरस्ताद् वर्तते एव। बहवः
काव्यादीनां पञ्चकाव्यादिकं कालिदासस्य वा अन्येषां वा काव्यादीनाम् अनुवादम् आरब्धवन्तः। केचन रामायणादीनां पुनर्लेखनं कृतवन्तः। क्वचित् संक्षेपः, क्वचित् विस्तारः, क्वचित् प्रक्षेपः, एतत् सर्वे विषयाः वर्तन्ते एव। यथा तथा अनुवादः नास्ति चेदपि अनुवादकोटौ वयं स्वीकुर्मः। तथैव ततः पश्चात् स्वतन्त्रग्रन्थानां लेखनम् आरब्धं। स्वतन्त्रकाव्यानां लेखनं, नाटकादीनां लेखनं च आरब्धवन्तः। इत्युक्ते भाषायाः विकासक्रमे प्रथमम् अनुवादः, अनन्तरं च स्वतन्त्रलेखनम् इति प्रवृत्तिः दृश्यते। एतद् ऐतिहासिकं सत्यम्। अतः भाषाविकासे आदौ अनुवादः अत्यन्तं प्रधानः विषयः भवति इति। अस्माकं दाक्षिणात्यः कश्चन विद्वान् DV गुण्डप्पमहोदयः इति श्रेष्ठः कन्नडकविः, सः अवदतु, अनुवादः तावत् कृषिकार्यात् पूर्वं वयं यत् भूकर्षणं कुर्मः तादृशकर्षणकार्यम्। अतः सर्वासु भाषासु तद् अपेक्षितमेव। कर्षणं सम्यक् भवति चेदेव अनन्तरं स्वतन्त्र कृषिः इत्युक्ते स्वतन्त्रसस्यवर्धनं भवितुमर्हति। अतः भाषाध्ययनदृष्ट्या, भाषासमृद्धिदृष्ट्या अनुवादः आदौ विधेयः, ततः पश्चात् भाषाविकासः स्वतन्त्रतया भविष्यति इति अवोचत्। एतत् सत्यमित्येव वयम् इतिहासम् अवलोकयामश्चेत् भाति। अनन्तरं च कवीनां कृते अपि एषः कश्चन सन्देशः इति अहं भावयामि। स्वतन्त्ररचनायाः अपेक्षया, इत्युक्ते स्वतन्त्रतया रचनाकरणस्य अपेक्षया अनुवादः अत्यन्तं कठिनः। स्वतन्त्रतया काव्यं लेखितं वा पुस्तकं लेखितं वा वयं स्वतन्त्राः, वयं निर्बद्धाः न भवेम, विशृङ्खलाः भवेम। किन्तु अनुवादे तथा न भवति। एषः अन्याधीनः भवति। अतः अयं स्वयं कविः भवेत्, प्रतिभावान् भवेत्, भाषाद्वये दक्षः स्यात्। एवं कवेः अपेक्षया, स्वतन्त्ररचनाकारस्य अपेक्षया बहुविधगुणाः अस्मिन् अपेक्षिताः वर्तन्ते। यदि कश्चन तादृशः पण्डितः आदौ अनुवादकार्यं कृत्वा ततः पश्चात् स्वतन्त्रलेखनाय प्रवर्तते चेत् तेन महान् लाभः भवति। उत्कृष्टग्रन्थाः अपि प्रकाशिताः भविष्यन्ति इति तस्य महोदयस्य आशयः इति मन्ये। अतः प्रादेशिकभाषाः इदानीं संस्कृतात् उपकृताः भूत्वा इदानीं सर्वात्मना समृद्धाः वर्तन्ते। याश्च प्रक्रियाः संस्कृतभाषायां न वर्तन्ते ततोधिकप्रक्रियाः प्रादेशिकभाषासु दृश्यन्ते। दीर्घकथाः, अनन्तरं कादम्बरी अथवा नावेल् इति यद्वदामः, तथैव लघुकथाः, स्पशकथाः, एवं बहुविधप्रकाराः, तथैव गीतानि, छन्दोविरहितानि गीतानि, अनन्तरं छन्दस्सु अपि प्रादेशिकभाषासु बहूनां नूतनानां छन्दसां प्रयोगः दृश्यते। अतः संस्कृतेन उपकृताः एताः भाषाः सर्वसमृद्धाः अभवन्। अतः इदानीम् अस्माभिः संस्कृतक्षेत्रे विद्यमानैः तस्य क्षेत्रस्य फलम् अस्माभिः प्राप्तव्यमस्ति। यतोहि पूर्वम् अस्माभिरेव जलं स्थापितं, सारः स्थापितः, संवर्धितः। अतः तस्य फलमपि अस्माभिः प्राप्तव्यम्। अतः अस्मिन् काले वयं स्थानिकभाषाभ्यः संस्कृतेन अनुवादं कृत्वा समकालिक जगतः कृते संस्कृतस्य समानत्वम् आनेतुं शक्नुमः। इदानीं जनाः तावत् पूर्वं यथा संस्कृतज्ञाः यथा पद्यकाव्यादिकम् इच्छन्ति स्म तथा इदानीन्तनाः न इच्छन्ति। पद्यकालः प्रायः अस्तङ्गतः। इदानीं गद्यकालः अत्यन्तं प्रखरतया शोभते। अतः संस्कृतेनापि गद्यकाव्यानाम् अथवा गद्यरचनायाः अपेक्षा वर्तते एव। किन्तु स्थानिकभाषासु यथा लेखनसौन्दर्यमस्ति अथवा स्थानिकभाषासु यथा अभिव्यक्तिः अस्ति, प्रेरणा, वैविध्यम् अस्ति,
तादृशप्रेरणां वैविध्यं च वयं झटिति संस्कृतेन स्वतन्त्रतया आनेतुं प्रायः न शक्नुमः। यतोहि वयं निरन्तरं संस्कृतेन चिन्तनं न कुर्मः इति कारणात्। यदि अस्माकं चिन्तनं निरन्तरं संस्कृतेन भवति तर्हि स्वतन्त्रतया वयं विनूत्नभावान् प्रकाशयितुम् अत्यन्तं समर्थाः भवेम। अतस्तावत् अस्माभिः आदौ अनुवादप्रक्रिया आरब्धव्या, यतोहि झटिति कवयः उत्पन्नाः न भवन्ति। पण्डितास्तु बहवः वर्तन्ते, भाषाद्वये ते समर्थाः। कथञ्चित् मातृभाषा वर्तते एव, तेलुगु कन्नड मराठी हिंदी गुजराती यत्किमपि कापि मातृभाषा वर्तते एव, संस्कृतं च जानन्ति। अतः अनुवादकार्ये ते झटित्येव प्रवर्तितुं समर्थाः। अतः अनुवादप्रक्रिया यदि समृद्धा भवति, बहवः संस्कृतज्ञाः पठितुं शक्नुवन्ति, नूतनग्रन्थानाम् आविष्कारः भवति। तादृशी प्रक्रिया अत्यन्तम् अपेक्षिता वर्तते संस्कृतस्य अपडेटिंग निमित्तम्। अतः संस्कृतस्य अपडेटिंग निमित्तम् इत्युक्ते समकालिकत्वम् आनेतुं झटिति अस्माभिः करणीयं कार्यम् अनुवादकार्यम्। अस्मिन् कर्मणि बहवः प्रवर्तन्ते इति मोदस्य विषयः। इतोपि अस्माकं शक्तिः वर्तते। ततः पश्चात् वयं आधुनिक स्वतन्त्रकाव्यानां निर्माणे, काव्यम् इत्युक्ते एकं वाक्यमपि काव्यं भवितुमर्हति, रसात्मकं स्यात्। अतः तादृश निर्माणे वयं समर्थाः भवेम। इदानीं काव्यस्य पूर्वतनस्वरूपस्य अपेक्षया नूतनप्रकाराः समागताः वर्तन्ते। वाट्सप् सन्देशेषु अपि लघु लघु वाक्येषु अपि काव्यत्वं दृश्यते। तथैव अस्माकम् अनुवादप्रक्रिया न केवलं पुस्तकानाम् अनुवादे, अपि तु नूतनप्रक्रियाः याः वर्तन्ते, वाट्सप् भवतु, ट्विट्टर् भवतु, अथवा यूट्यूब् मध्ये प्रसारणं भवतु, तथैव लघु लघु अड्वर्टैस्मेण्ट् प्रकटनानाम् अनुवादः वा भवतु, अथवा धारावाहिकानाम् अनुवादः भवितुमर्हति। एवं बहुविधप्रक्रियासु अस्माभिः प्रवृत्तिः दर्शनीया एव। के पठन्ति के शृण्वन्ति इत्यत्र चिन्ता न करणीया। यतोहि एकस्य राज्यस्य जनाः प्रायः 4 कोटिपरिमिताः भवेयुः, ततोधिकाः क्वचित्, ततः अपि अल्पाः अपि सन्ति। अस्सामी सदृशभाषाणाम् अल्पाः एव सन्ति इति मन्ये। तेषाम् अपेक्षया अस्माकं संस्कृतज्ञानां संख्या न्यूना तु नास्ति। यतोहि भारतस्य सर्वराज्येषु संस्कृतज्ञाः सन्ति। विदेशेषु अपि बहवः संस्कृतं जानन्ति, सम्यक् अध्ययनं च कृतवन्तः। अतः संस्कृतज्ञानां प्रपञ्चः कोऽपि संक्षिप्तः अथवा कुब्जः नास्ति। अतः यदि एकस्य राज्यस्य जनः स्वभाषायाः साहित्यनिर्माणे प्रवृत्तः भवति, तर्हि अस्माभिः कुतो वा न। अतः वयं झटिति तत् कार्यं कर्तुं समर्थाः एव। अतः संस्कृतेन अनुवादस्य अनिवार्यता वर्तते। तर्हि संस्कृत अनुवादस्य विषये अनुवादकाः भूत्वा वयं कथम् अग्रे गन्तुं शक्नुमः, तत्र अनुवादस्य प्रक्रिया का, सामान्य मार्गः कः इति विषये अहं किञ्चिदिव भवतां पुरस्तात् उपस्थापयामि। अनुवादः इति काचन कला भवति। ट्रान्स्लेशन् इस् एन् आर्ट् इति SV रघुनाथाचार्यः इति देहल्याः अनुवादपरिषदः मुख्यः आसीत्। सः उक्तवान्, अनुवादः कला भवति। कला कदाचित् जन्मना एव सिद्ध्यति, कदाचित् प्रयत्नेन अपि सिद्ध्यति। सर्वे जन्मना एव निपुणाः न भवन्ति। यथा काव्ये वयम् अभ्यासेन, बहूनां काव्यानाम् अध्ययनेन शक्तिं सम्पादयामः। शक्तिर्निपुणता इत्यादि श्लोकेषु यथा वर्णितं तत् अस्ति, तथैव अनुवादः अपि तथैव साध्यः। अतः अस्माभिः एषा कला अधिगन्तव्या भवति। केचन वदन्ति अनुवादः पुनःसृष्टिः इति। यथा विश्वामित्रः पुनःसृष्टिं कृतवान्, सृष्टेः प्रतिसृष्टिः एव अनुवादः इति। सृष्टेः प्रतिसृष्टिः इति वयं वक्तुं न शक्नुमः। प्रतिसृष्टिः इत्युक्ते विरुद्धा सृष्टिः कदाचित्, अथवा तत्तु तिरस्कृत्य समागता सृष्टिः इत्यपि अर्थः स्यात्। अतः वयम् अनुसृष्टिः इति वदामः। अनुसृत्य सर्जनम् इति
अर्थं स्वीकुर्मः। अतः अनुवादः अनुसृष्टिः इति वक्तुं शक्नुमः। इतोपि कश्चन विलमो विट् इति कश्चन वैदेशिकः अनुवादशास्त्रकोविदः एवम् अवदत्, ट्रू ट्रान्स्लेशन् ईस् किमुक्तवान्, मेटम्सैकोसिस् इति। तस्य अर्थः अस्ति अनुवादः परकायप्रवेशः एव इति। अनुवादकः मूलकर्तुः शरीरे अथवा आत्मनि अथवा मनस्सु प्रवेशं करोति चेदेव, परकायप्रवेशं करोति चेदेव सः तस्य इच्छां विवक्षां ज्ञातुं शक्नोति, तदा सः समर्थः। कः उक्तवान् इदं नन्दनभट्ट? एषः विलमो विट् इति कश्चन महाशयः अवदत्। तस्य पुस्तकस्य नाम आवश्यकं चेदपि अहम् अनन्तरं दातुं शक्नोमि। अयं महाशयः एवं परकायप्रवेशादेव अनुवादे सिद्धिर्भवति इति सः उक्तवान्। एवम् अनुवादः सामान्यकार्यं न भवति इति तु वयमपि जानीमः, तथापि वयं कर्तुं समर्थाः शक्नुमः इत्येव अहं चिन्तयामि। अनुवादस्य सीमा इत्युक्ते संस्कृतेन बहवः अनुवादं कृतवन्तः, केचन शब्दशः अनुवादं कृतवन्तः। तेलुगुभाषायां वाविल्ल प्रेस् इति अस्ति, ते तावत् सर्वविधकाव्यानां संस्कृतस्य महद्ग्रन्थानाम् अनुवादं कृतवन्तः एव। बहवः संस्कृतात् स्वभाषासु अनुवादं साधितवन्तः, किन्तु संस्कृतात् अन्यभाषासु अनुवादे ये क्लेशाः, ते एव क्लेशाः अन्यभाषाभ्यः संस्कृतेन अनुवादे भवन्ति इति वक्तुं न शक्नुमः। संस्कृतात् अनुवादः सुलभः इति नाम महान् कष्टकरः नास्ति, भारतीयभाषाणां विषये वदामि, यतोहि संस्कृतिः अत्र समाना अस्ति। इति कारणात् भारतीयाः सर्वे अपि संस्कृतग्रन्थानाम् अनुवादं सुलभतया स्वीकर्तुम् अङ्गीकर्तुं शक्नुवन्ति, अनुवादकः अपि सुलभतया अनुवादं कर्तुं शक्नुवन्ति। किन्तु स्थानिकभाषाभ्यः इत्युक्ते तेलुगु, कन्नड अथवा हिन्दीतः संस्कृतेन अनुवादे बहवः क्लेशाः वर्तन्ते। अतः गमनं सुकरम्, आगमनं कष्टाय। अतः अत्रत्य अवरोधाः अवश्यम् अधिगन्तव्याः एव भवन्ति। अतस्तावत् अनुवादस्य प्रक्रियाविषये किञ्चित् अस्माभिः ज्ञातव्यम्। तत्र संस्कृतिः सर्वदा महान् अवरोधं कल्पयति अनुवादसन्दर्भे, किन्तु सः अवरोधः भारतीयभाषासु भारतीय अनुवादकानां कृते न भवति। संस्कृतात् यदि भवान् इंग्लिश् वा अथवा इंग्लिश्तः संस्कृतं प्रति वा कर्तुम् इच्छति तर्हि महान् क्लेशः अस्ति। तत्र संस्कृतिः इति विषयः अवरोधं जनयति प्रथम अवरोधरूपेण। ते अत्रत्यान् बहून् विषयान् नाम शब्दान्, पारिभाषिकपदान्, आचरणान् च न जानन्ति एव। तेषामपि चिन्तनक्रमं वयं न जानीमः। अतः एतादृशसन्दर्भाः असकृत् समायान्ति। अतः वयं स्थानिकभाषाभ्यः इत्युक्ते भारतीयभाषाभ्यः संस्कृतेन अनुवादे अयं क्लेशः अस्मान् न बाधते। किन्तु अन्ये बहवः अवरोधाः सन्ति, ते अस्माभिः अधिगन्तव्याः। प्रथमः विषयः अस्ति व्याकरणं। व्याकरणपरीक्षितशब्दानाम् एव उपयोगः संस्कृतेन करणीयः। अयं सम्प्रदायः सर्वथा अस्माभिः पालनीयः, अन्यथा संस्कृतस्य वैशिष्ट्यमेव नश्यति। वयं लक्षशः वर्षाणां पूर्वतनं रामायणम् इदानीं तथैव पठित्वा तमेव अर्थं गृह्णीमः इत्यस्य कारणं व्याकरणमेव। अतः अस्माभिः इदानीं लिखितम् अस्माकं पौत्रैर्वा अथवा अस्माकं गोत्रजैर्वा ज्ञातव्यम् इत्युक्ते अस्माभिः अवश्यं व्याकरणशुद्धशब्दानामेव प्रयोगः करणीयः। अतः तत्र महान् प्रयासः करणीयः। तथैव
स्थानिकभाषाः किञ्चित् ललितभाषाः भवन्ति। स्थानिकभाषायां प्रयोगाः अत्यन्तं व्यावहारिकाः भवन्ति, किन्तु संस्कृतेन तान्येव वाक्यानि अत्यन्तं गाम्भीर्यं प्राप्नुवन्ति। संस्कृतभाषायाः अयं स्वभावः। एतत् सर्वदा किञ्चित् विशेषतया गम्भीरभाषा इति अस्माकम् अनुभवे एव आगच्छति। अतः संस्कृतभाषा गम्भीरभाषा इति कारणात् हास्यरचनानाम् अभावः अपि संस्कृते न्यूनतया दृश्यते। तेलुगुभाषायाः एकं हास्यकणिकाम् अथवा स्थानिकभाषायाः एकं चुट्कुले वयं संस्कृतेन अनुवादं कुर्मः चेत् तथा हासं न जनयति। तत्र पदप्रयोगे एव कदाचित् हासः गोपितः भवति। तस्य एफेक्ट अथवा तस्य इम्पैक्ट अस्माकं संस्कृतभाषायां यदा अनुवादं कुर्मः तथा न भवति। संस्कृतभाषा काचन गम्भीरा भाषा, सुसंस्कृता भाषा इति अस्माकम् अनुभवे एव अस्ति। यदि कश्चन पोलिस् जनः किञ्चित् रौद्राकारः यदि एकं हास्यकणिकां वदति, हास्यं करोति, तर्हि जनाः न हसन्ति, भीतिमेव अनुभवन्ति। तथैव स्थानिकभाषाभ्यः संस्कृतेन अनुवादं यदा विशिष्य हास्यरसस्य कुर्मः तदा क्लेशाः भवन्ति। सामान्यविषयाणाम् अनुवादे क्लेशः नास्ति। शृङ्गारादिविषयाणाम् अनुवादे तु सर्वत्र सर्वभाषासु आनुकूल्यं भवत्येव, यतोहि सः रसः सर्वेषु अन्तर्निहितः, इन्बिल्ट् तत्। अतः सुलभतया सुलभग्रहणं भवति। किन्तु हास्यरसस्य अनुवादे महान् क्लेशः। अतः संस्कृतभाषायाम् अपि केचन यद्यपि संस्कृतभाषा समृद्धभाषा तथापि कतिपय विषयेषु न्यूनताः दृश्यन्ते। एकं लघु उदाहरणं वक्तुम् उद्युक्तः आसम्। तेलुगुभाषायां चप्पका उन्दी इत्युक्ते कटुः इत्यादिकं किमपि नास्ति। संस्कृतभाषायां किं वक्तव्यम् इति प्रश्नः उदेत्येव। तर्हि अरुचिः इत्यादिकं किमपि अस्माभिः प्रयासः करणीयः। अरुचिः इति कथनमात्रेण श्रोता यः तेलुगुभाषां न जानाति सः सन्तुष्टः न भवति। भोः तेलुगुभाषायां चप्पगा उन्दी इति एकेनैव पदेन भवान् व्यवहरति, संस्कृतभाषायां न रुचिः अरुचिः इति प्रयासं करोति। हिन्दीभाषायां फीका कापि इति वदन्ति, यत्र शर्करादिकं न भवति। तथा वयं संस्कृतेन वक्तुं न शक्नुमः। उदाहरणान्तरमपि अहं दातुं शक्नोमि। इदानीं तेलुगुभाषायां नोरु मौत्, फेस् मुखम् इति उभयत्र पदद्वयम् अस्ति, किन्तु संस्कृतभाषायां मुखम् इति वदति चेत् मौत् स्वीकरणीयं वा फेस् वा इति प्रश्नः आगच्छति। अस्तु, वदनम् इति स्वीकुर्मः, शब्दद्वयं तु अस्ति, किन्तु उभयोः अपि वदनम् इत्यस्य मुखम् इत्यपि अर्थः अस्ति, इत्युक्ते मौत् इत्यपि अर्थः अस्ति, फेस् इत्यपि अर्थः अस्ति। यद्यपि अस्माकं भाषा समृद्धभाषा तथापि एतादृशक्लेशाः संस्कृतभाषायामपि वर्तन्ते। मम कथनस्य अयम् अभिप्रायः, वयं संस्कृतेन यदा अनुवादे प्रवृत्ताः भवेम, अस्माकं स्वभाषायाः अथवा मूलभाषायाः संस्कृतस्य च साम्यं केषु विषयेषु, वैरुध्यं केषु विषयेषु, क्लेशाः केषु विषयेषु इति विषये अस्माकं स्पष्टता स्यात्। तदा एव वयम् अत्यन्तं समर्थतया वयं निर्वहणं कर्तुं शक्नुमः। अनन्तरं च बहूनां पदानां कोशसम्बद्धान् एव अर्थान् वयं जानीमः, किन्तु व्यावहारिक अर्थानां संस्कृते वयं न जानीमः। किमर्थं? संस्कृतं व्यवहारे नास्ति इदानीम्। अतः कोशगत अर्थमात्रेण व्यवहारः न सिद्ध्यति। अतः अस्माभिः साहित्ये, संस्कृतसाहित्ये, पूर्वतनसाहित्ये विद्यमानानाम् एतत् समानशब्दानां, संवादिशब्दाः इति वदन्ति, समान अर्थबोधकशब्दानाम् अन्वेषणम् अस्माभिः करणीयम्। तेषां शब्दानां जीवः, चैतन्यं कुत्र अस्ति इति अस्माभिः अन्वेष्टव्यं। तदा अस्माकं कृते टेन्शन्, अनन्तरम् इरिटेशन्, एवम् एतादृश इदानीं नूतनपदानि, नाम भाववाचकानि वा भवन्तु, क्रियावाचकानि वा भवन्तु, पदानि संस्कृते उपलभ्यन्ते।
यतोहि ते अवश्यमेव एतादृशभावानाम् अनुभूतिं प्राप्तवन्तः एव भवन्ति। अतः तादृश तत्संवादिशब्दानाम् अन्वेषणम् अस्माकं प्रधानं कार्यं भवति। अतः तादृश प्रयासः अस्माभिः अवश्यं करणीयः। तृतीयः विषयः अस्ति अस्माभिः कीदृश अनुवादस्य कः प्रकारः स्वीकरणीयः इति। वयं साधारणतया अनुवादः इति यदा वदामः मूलभाषायाः यः प्रकारः स एव प्रकारः अस्माभिः स्वीकरणीयः इत्यपि केचन वदन्ति। तत् कदाचित् एव साध्यं भवति, कदाचित् साध्यं न भवति। उदाहरणार्थम् अहं तेलुगुतः एकस्य पद्यस्य अनुवादं कुर्मः। तस्मिन् छन्दसि संस्कृते प्रयोगाः न दृश्यन्ते। तत् छन्दः एव संस्कृतभाषायां नास्ति। नूतनछन्दसां सृष्टिः यद्यपि निषिद्धा नास्ति, तथापि व्यवहारपथे नास्ति। तेलुगुभाषातः वेमनशतकम् इत्यादीनाम् अनुवादप्रक्रियां रवा श्रीहरिमहाभागाः तादृशाः महन्तः कृतवन्तः। तथैव नाम लघुगुरु यथा अस्ति तथैव संस्कृतभाषया अपि कृतवन्तः। तथा अपि कर्तुं शक्नुमः। कदाचित् संस्कृतभाषायां ये प्रसिद्धविषयाः वर्तन्ते तेषाम् अनुसरणेनापि वयं कार्यं साधयितुं शक्नुमः। अनन्तरं च अत्यन्तप्रधानः विषयः अस्ति अस्माकम् अनुवादं कः पठति इति। पाठकः कः, तस्य उपरि कीदृशपरिणामः भवति, तद् अस्माकं प्रधानविषयः स्यात्। यतोहि पूर्वतनकाले अनुवादः इत्युक्ते मूलभाषायाः विधेयः भूत्वा अनुवादकः यत् अनुवादं करोति स एव अनुवादः ग्राह्यः आसीत्। अनुवादः कथञ्चिद्वा भवतु नाम अनुवादात् परं, किन्तु मूलभाषायाः विधेयः अस्ति वा सः अनुवादः इत्ययमेव विषयः प्रधानः आसीत्। किन्तु इदानीं तथा नास्ति। इदानीं कालः परिवर्तितः। इदानीं पाठकस्य उपरि कीदृशप्रभावः भवति तदेव प्रमाणम्। अतः अस्माभिः विशेषतया अस्माभिः अवधेयः अंशः अस्ति पाठकः कः, तस्य उपरि कीदृशप्रभावः मम अनुवादेन भवति इत्ययम् अंशः अत्यन्तं प्रधानः भवति। अतः अस्माभिः एतद्विषये महद् अवधानं देयमिति मे भाति। अनन्तरं भाषा इति काचन लघु जलाशयः, लघु सरोवरः न भवति। भाषा इति एतत्तु महत् समुद्रं भवति। स्थानिकभाषायाः चिन्तनं यदा कुर्मः, स्थानिकभाषासु वयं माण्डलिकानि दृश्यामः। माण्डलिकम् इति वदन्ति। नाम स्थानिकभाषा, अत्यन्तस्थानिकभाषा। विभिन्न जिल्लासु विभिन्न प्रकारकेण भाषणं कुर्वन्ति। हिंदी भाषा भवतु, मराठी भवतु, एकैकस्मिन् प्रान्ते एकैकप्रकारक व्यवहारः दृश्यते। अतस्तावत् अस्माभिः अवश्यमेव माण्डलिकभाषाभ्यः संस्कृतेन अनुवादः इति विषयः महान् गभीरः क्लेशदायकः भवति। किमर्थं क्लेशदायकः भवति इत्युक्ते संस्कृते तथा माण्डलिकप्रयोगाः न सन्त्येव। अतः माण्डलिकभाषाभ्यः इत्युक्ते स्थानिकभाषाभ्यः, अत्यन्तस्थानिकभाषाभ्यः यदा अनुवादं कुर्मः तदा तस्य एफेक्ट् अत्र नागच्छत्येव। एतद् अत्यन्तं विशिष्टः अंशः भवति। यतोहि संस्कृते सर्वं समानं, तत्र माण्डलिकम् इति स्थानिकभाषा इति विषयः नास्त्येव। अतः एतद् अस्माभिः अवगन्तव्यम्। अनुवादस्य प्रधानतया विशेष क्लेशदायक अंशाः कतिपय वर्तन्ते। ते के अंशाः इति अहम् एकवारं भवतां पुरस्तात् संस्थाप्य अनन्तरं च अनुवादस्य विषये संक्षेपेण एव सूचयामि। डॉक्टर सेवरी इति कश्चन महाशयः आसीत्। सः कतिपय अंशान् उपस्थापितवान् अस्ति।
केते अंशाः इत्युक्ते सः परस्पर विरुद्ध षट्क विरुद्ध द्वन्द्व षट्कम् अथवा युग्म षट्कम् इति वक्तुं शक्नुमः। अत्र विरुद्ध षट्कम् एकवारं भवन्तः पठन्ति चेत् एतत् अत्र अनुवादस्य क्लेशाः सम्यक् दृश्यन्ते। अहं केवलं शीघ्रतया एतत् विषयं भवतां पुरस्तात् उपस्थापयामि। अत्यन्तं कुतूहलदायकः अयं विषयः। अनुवादः मूलस्य शब्दान् दद्यात् इति एकं स्टेट्मेंट्, परस्पर विरुद्धं स्टेट्मेंट्स् अत्र वर्तन्ते। अनुवादः मूलस्य भावान् दद्यात् इति केचन वदन्ति। अतः अनुवादः वस्तुतः किं दद्यात्? अनुवादः मूलस्य शब्दान् दद्यात् वा अथवा अनुवादस्य मूलस्य भावान् दद्यात् वा इति प्रश्नः उदेत्येव। द्वयमपि समीचीनमित्येव अस्मभ्यं भाति। अनन्तरम् अनुवादः पठनावसरे मूलस्य अनुभूतिं दद्यात्। इत्युक्ते अहं मूलं पठन् अस्मि इति चिन्तनम् अस्माकं स्यात्। अनुवादः पठितुम् अनुवादवदेव भवेत्। नाम अनुवादमेव पठन् अस्मि इति अनुभवः पाठकस्य स्यात्। एतादृश एतदस्ति। अनन्तरं च तृतीयमस्ति अनुवादः कथं भवेत् इत्युक्ते अनुवादः अनुवादकस्य शैल्या भवेत् इति वर्तते। अतः अनुवादः अनुवादकस्य शैल्या भवेत् वा अथवा यः मूलजनः भवति नाम मूललेखकः भवति तस्य शैल्या भवेत् वा इति प्रश्नः उदेत्येव। इदानीं पश्यन्तु चतुर्थः विषयः। अनुवादः मूलकृतेः समकालिकः इव भवेत्। अनुवादः अनुवादकस्य कालिकः भवेत्। अनुवादकः स्वयं किमपि योजयितुं वा अथवा परित्यक्तुं वा स्वतन्त्रः नास्ति। षष्ठः विषयः अस्ति पद्यं पद्यरूपेण एव अनुवदेत्। नाम पद्यं पद्यरूपेण एव सः अनुवादं कुर्यात्। नास्ति कालः अन्यथा अस्ति। पूर्वं श्लोकरूपेण वा पद्यरूपेण वा लिखितवन्तः, इदानीं पद्यं कोऽपि पठितुम् उत्साहं न दर्शयति। अतः गद्यरूपेण तस्य अनुवादः भवितुमर्हति। अनुवादः तथैव करणीयः इति केषाञ्चन मतिः। इदानीम् एतद् एकवारं वयम् अवलोकयामः चेत् एतादृशविरुद्धवचनानि अनुवादस्य सिद्धान्तरूपेण भवितुं नार्हन्ति इति अस्मभ्यं भाति। किन्तु परस्परविरुद्धांशाः अपि सिद्धान्तवत् भवितुम् अर्हन्ति इति वयं किञ्चित् सूक्ष्मेक्षया पश्यामः चेत् ज्ञातुं शक्नुमः। अनुवादः मूलस्य शब्दान् दद्यात् इत्युक्ते शब्दशः अनुवादः स्यात्। मूले विद्यमानशब्दानां समानार्थकशब्दपरिकल्पनया एतद् अस्माभिः साधनीयम् इति तस्य अर्थः। तत्तु अपेक्षा। अनुवादः इत्युक्ते तदेव। किन्तु कदाचित् शब्दस्य स्थाने शब्दस्य संस्थापनम् इत्युक्ते वर्ड टू वर्ड ट्रान्स्लेशन् क्वचित् न शक्यते एव। तादृशसन्दर्भे अनुवादः मूलस्य भावस्य हानिः यथा न स्यात् तथा सः कुर्यात् इति तस्य भावः। नाम अत्र अनुवादः मूलस्य शब्दान् दद्यात् इति प्रथमप्रधानपक्षः। अनुवादः मूलस्य भावान् दद्यात् इति कनिष्ठपक्षः। अतः एतद्द्वयमपि अनुवादस्य लक्षणं भवितुम् अर्हति। किन्तु प्राधान्यं यत्र शब्दस्य स्थाने शब्दसंस्थापनेन अनुवादः शक्यते तर्हि अवश्यमेव तदेव करणीयम्। तद् यदा न शक्यते तर्हि अवरतः मूलस्य भावस्य यथा हानिः न भवेत् तथा अनुवादः करणीयः। अनुवादः पठनावसरे मूलस्य अनुभूतिं दद्यात् इत्युक्ते यः पाठकः अस्ति अनुवादस्य सः अहं मूलमेव पठन् अस्मि इति अनुभूतिं सः प्राप्नुयात्। एषा अपेक्षा। अनुवादः पठितुम् अनुवादवदेव भवेत्। अत्रापि अनुवादः मूलस्य भावम् अनुभूतिं एफेक्ट्स् एतद् भवन्ति किल
तत्सर्वं दद्यात् इति अपेक्षा। किन्तु विभिन्नकारणैः अनुवादः तथा अनुभूतिं दातुं न समर्थः भवति। तादृशसन्दर्भे न्यूनातिन्यूनम् अनुवादः पठितुम् अनुवादवद्वा भवेत्। अतः उपरि विद्यमानः उत्तमः पक्षः द्वितीयं विद्यमानं विवरणं तावत् अधमः पक्षः। तृतीयम् अनुवादः मूलस्य शैल्या भवेत्। मूलं यथा अस्ति, मूलस्य शैली नाम कदाचित् बाणभट्टस्य कादम्बरी अस्ति, तत्र शब्देषु एव सौन्दर्यं, शब्दलालित्यं वर्तते, अथवा शब्दस्य वेगः, तस्य गाम्भीर्यं इत्यादिकं तत्र वर्तते। किन्तु समासभूयिष्ठस्य तस्य बाणभट्टस्य कादम्बरी ग्रन्थस्य अनुवादः तथैव अन्यभाषासु शक्यते वा इत्युक्ते कदाचित् सन्देहः। केचन तादृश अनुवादानपि साधितवन्तः, अतः असम्भवमिति वक्तुं न शक्नुमः, किन्तु कष्टसाध्यम् इति वयं वक्तुं शक्नुमः। अतः मूलस्य शैल्या एव भवेत्, तादृशगाम्भीर्यं, तादृश ओघः, ओजस्विता सर्वं भवेत्। नास्ति, तद् न शक्यते, तर्हि अनुवादः अनुवादकस्य शैल्या वा भवेत्। अनुवादकः एव काञ्चन शैलीं आधृत्य यथा पाठकः आनन्दितः भवति, मूलस्य भावम् अवगन्तुं सम्यक् शक्नोति, तादृश प्रयोगः करणीयः। अनन्तरं च अनुवादः मूलकृतेः समकालिकः इव भवेत्। सत्यं, यतोहि वयं प्राचीनम् इति ग्रन्थम् इदानीं पठामः, अयं ग्रन्थः प्राचीनः इति भावनया एव पठामः, अतः तादृशकालस्य समकालस्य भावं न चेत् अनुभूतिं दद्यात्। यदि कदाचित् तादृश अनुभूतिः प्रापयितुं न शक्या, तर्हि अस्माभिः इदानीन्तनकालस्य वा नाम किञ्चिदिव परिवर्तनेन सह तादृश अनुवादः दातव्यः। अनन्तरं पञ्चममस्ति अनुवादकः। एतद्विषये बहु चर्चा सर्वदा प्रचलति। अनुवादकः स्वयं किमपि न योजयेत् इति महान् दृढः पक्षः अत्यन्तं प्राचीनः। अनुवादः एकमात्रामपि न योजयेत् इति पूर्वतनानां महान् आग्रहः आसीत्। इदानीं तादृश आग्रहः न दृश्यते। अथवा परित्यजेत्, न योजनीयं न परित्यक्तव्यम् इति अत्यन्तप्राचीनः कश्चन पक्षः। किन्तु अनुवादकः स्वयं किमपि न योजयेत् न परित्यजेत्, किन्तु केषुचित् सन्दर्भेषु अनुवादसन्दर्भे मूले अनवश्यकविषयाः अथवा द्विरुक्तयः अथवा बहुवारं चर्वितचर्वणं वा पाठकाय जामितां जनयति। पुनः पुनः कथनस्य अपेक्षा न भवति। तादृशसन्दर्भे सः अनुवादकः परिहर्तुं स्वतन्त्रः इति इदानीन्तन अनुवादसिद्धान्तः अङ्गीकरोति। प्राचीनं काले तथा नासीत्। एकः एव श्लोकः बहुवारम् आवृत्तः भवति चेदपि तथैव अङ्गीकृतः। रामायणादिषु वयं बहून् श्लोकान् तथा द्रष्टुं शक्नुमः। अतः वयं सैद्धान्तिकाः अथवा इदानीन्तनसिद्धान्तः अनुवादकः कदाचित् किञ्चित् योजयितुं वा परित्यक्तुं वा किञ्चित् स्वातन्त्र्यम् अर्हति इत्येव अङ्गीकृतम्। अन्तिमवैरुध्यमस्ति पद्यं पद्यरूपेण एव अनूदितं भवेत् इति पक्षः। सत्यं, नाम प्रकारः, मूलस्य यः प्रकारः अनुवादस्यापि स एव प्रकारः भवेत् इति नियमः। तदनुसारेण पद्यं पद्यवदेव अनुवदेयुः, अनुवादकस्य एतत् कर्तव्यं भवति, तद् अङ्गीकुर्मः। किन्तु पद्यं तथैव अनुवादं कर्तुं यदि न शक्यते तर्हि किं करणीयम् इति विषयः अस्माभिः चिन्तनीयः। पद्यं पद्यवदेव केचन बहवः अनुवादं कृतवन्तः। अहं कन्नडभाषायाः एकम् उदाहरणं भवतां पुरस्तात् उपस्थापयामि। लीड् कैण्ड्लि लैट् इति अत्यन्तं
प्रसिद्धम् आङ्ग्लपद्यं तद् बहु सुप्रसिद्धं वर्तते। तस्य अनुवादं BM श्रीकण्ठय्य इति कश्चन आङ्ग्ल-कन्नड-भाषा कोविदः अकरोत्। करुणाळु बा बेळके मुसुकिदी मब्बिनली कೈ ಹಿಡಿದು ನಡೆಸೆನ್ನನು इति। तत्र मूल पद्यस्य यादृश प्रभावः, यादृशी कोमलता लालित्यं वर्तते तथैव तस्य अनुवादः कृतः, किन्तु शब्दशः अयम् अनुवादः नास्ति। तथापि तादृश प्रभावपूर्णः अनुवादः तेन साधितः। एवं बहुभिः प्रतिभावद्भिः तादृश अनुवादाः कृताः पद्यं पद्यरूपेण एव। यदि अनुवादकः तादृश प्रतिभावान् न भवति तर्हि गद्यम् आश्रयणीयं भवति। अनन्तरं च पूर्वं पद्यम् इच्छन्ति स्म, इदानीन्तनाः गद्यमेव इच्छन्ति। अतः कालः परिवर्तितः अस्ति। अतः अस्माभिः कालमनुसृत्य अनुवादः करणीयः, अन्यथा पाठकः न पठति। यदि पाठकः न पठति तर्हि अनुवादेन को लाभः? अतः पद्यं गद्यरूपेणापि अनुवादः कर्तुं शक्यः, तत्तु करणीयं च। अन्यथा तस्य पाठकः एव कोऽपि न भवति तर्हि पद्यं पद्यरूपेण वा अथवा अन्यरूपेण लिखित्वा किं वा साधयति। अतस्तावत् एतदपि साधु एव इति वैरुध्यषट्कस्यापि वयं समन्वयं साधितवन्तः। एतद् वैरुध्यषट्कम् इत्येव, कांट्रास्टिंग पेयर्स ऑफ सेवरी। सेवरी इत्युक्ते कश्चन महाशयः, सः ट्रांसलेशन इज एन आर्ट इति एकं पुस्तकं लिखितवान्, तत्र एतत् सर्वं सः उपस्थापितवान् अस्ति। अतः एतत्तु पूर्वतनकालस्य जनानां चिन्तनम्, आधुनिकजनानां चिन्तनम्। एवं वयम् एतस्य किं वयम् एतत्तु साधयितुं शक्नुवन्तः स्मः। अनुवादस्य प्रकाराः के भवितुम् अर्हन्ति? यतोहि अनुवादे कति प्रकाराः सन्ति इति विषये एव बहु चर्चा वर्तते। एते मतभेदाः इति वक्तुं न शक्नुमः, किन्तु अनुवादप्रपञ्चस्य विस्तृतिः तथा अस्ति। अतः 20 प्रकारान् दर्शयन्ति। ततः पूर्वम् एतस्य अयं विचारः परिहर्तुमपि शक्यः इति मे भाति। यतोहि अनुवादस्य प्रकाराणां विषये वयम् अत्यन्त विस्तृततया इदानीं चर्चां कुर्मः चेत् कालातिक्रमः भवेत्, निर्वाहकानां क्लेशः अपि भवेत्। अतः अहम् अत्यन्तं प्रधानम् एकम् अनुवादकेभ्यः मार्गदर्शकभूतं पोस्ट गेट इति महाशयस्य तत्त्वपञ्चकं भवतां पुरस्तात् उपस्थापयामि। एतस्य उपस्थापनात् परम् अहम् उपसंहरामि च। पोस्ट गेट इति महाशयः अनुवादक्षेत्रस्य अत्यन्तं सुप्रसिद्धः गतशतकस्य संशोधकः। पूर्वतनानाम् अनुवादसम्बद्धसिद्धान्तानां गभीरम् अध्ययनं कृत्वा सर्वेषां समाहाररूपेण सः सार्वकालिकं किञ्चित् सिद्धान्तं प्रतिपादितवान्। एतदेव पोस्ट गेट महाशयस्य प्रिन्सिपल्स्। एतत् तत्त्वपञ्चकम् इति अनुवादः कृतः। तत्त्वपञ्चकेन नाम पञ्चानाम् एतेषां तत्त्वानाम् अनुसरणेन कश्चन विद्वान् नाम भाषाद्वये यः विद्वान् सः अनुवादं कर्तुं शक्नोति, कृतस्य अनुवादस्य मौल्याङ्कनमपि कर्तुं शक्नोति। अतः अनुवादं कर्तुं तथैव अनुवादस्य मौल्याङ्कनं च कर्तुं एतद् मार्गदर्शनम् उपयुक्तं भवति। अतः एतस्य तत्त्वपञ्चकस्य विषये अहं किञ्चिदिव भवतां पुरस्तात् उपस्थापयामि। विधेयता तत्त्वं, प्रिन्सिपल ऑफ फिडिलिटी।
अनुवादकः मूलस्य विधेयः स्यात् इति प्राचीनकालात् बहुभ्यः शतकेभ्यः अनुवादसिद्धान्तकर्तॄणाम् आघोषः। मूलस्य अनुसरणमेव प्रधानविषयः। कथञ्चिदपि अनुवादकः किमपि न योजयेत्, नाम स्वहस्तक्षेपं न कुर्यादेव, सः यन्त्रवत् कार्यं कुर्यात् इति ते महता स्वरेण उद्घोषितवन्तश्च। अयं सर्वमान्यः विषयः अपि। यदि अनुवादकः एव प्रक्षेपं कर्तुं प्रक्षिपति किमपि अथवा अपक्षिपति, किञ्चित् योजयति, किञ्चित् निष्कासयति अथवा अपसारयति, तर्हि अस्य हस्तक्षेपवशात् अनुवादं यः पठति सः कष्टम् अनुभवति। अतः अनुवादस्य यद् उद्देश्यमस्ति तत् सफलं न भवति। अतः फिडिलिटी, विधेयता इति विषयः अत्यन्तं प्रधानः विषयः इति सर्वमान्यविषयः, सर्वैः एतत् स्वीकृतं। फेथ्फुल्नेस् इति नाम्ना एतस्य कृतः। अत्र होमर् इति कश्चन कविः प्रसिद्धः, सः एवं वदति, द ट्रान्स्लेटर्स् फर्स्ट ड्यूटी इज ए हिस्टोरिकल वन टू बी फेथ्फुल इति सः उक्तवान्। अतः सर्वमान्यः अयं विषयः अस्ति। अतः कोऽपि मूललेखकस्य उद्देश्यं विरुध्य न गच्छेत्। अयं तस्मै ततः अपेक्षया अयं यद्यपि विद्वान् स्यात्, पण्डितः स्यात्, प्रतिभावान् अपि स्यात्, तथापि सः अत्यन्तं विधेयः, विनयशीलः स्यादेव। द्वितीयमस्ति प्रिन्सिपल् आफ् दि प्लेजर् आफ् द रीडर्, आनन्दतत्त्वम्। पाठकः, अनुवादस्य पाठकः यः भवति तस्य अनुभूतिः रक्षणीया। सः आनन्दार्थम्, अनुभूतिं प्राप्तुमेव सः अनुवादं पठति। अतः एतत् पाठकस्य यत् रसानुभूतिः वर्तते, सा अनुभूतिः अवश्यम् अनुवादकेन रक्षणीया, तदतिक्रमः न करणीयः। अनुवादकः अनुवादं यः पठति सः आनन्दम् अनुभूयात् इति धिया प्रथमसूत्रस्य अतिक्रमणं, नाम विधेयता तत्त्वस्य अतिक्रमणं न कुर्यात्। तदधीनमेव एतद् आनन्दतत्त्वं स्यात्। अतः प्रथमस्थाने विधेयतत्त्वम् अस्ति, विधेयता तत्त्वं। द्वितीयम् आनन्दतत्त्वं द्वितीयस्थाने अस्ति। तृतीयमस्ति मूलाभासता तत्त्वं, प्रिन्सिपल् आफ् दि आरिजिन्। इतः पूर्वं वयं दृष्टवन्तः, अनुवादः मूलं यदा पठति, मूलस्यैव पठनम् अहं कुर्वन् अस्मि इति तादृशभावं पाठकाय दद्यात्। यः अनुवादं पठति स एव तथा चिन्तयेत्। मूललेखकः एव अस्यां भाषायां लिखितवान् स्यात्, यदि लिखितवान् तर्हि एवमेव लिखति स्म इति चिन्तनं पाठकस्य स्यात्। नाम मूललेखकः एव अस्यामपि भाषायां लिखितवान् इति भावः पाठकस्य मनसि स्यात्। तादृश अनुवादः अपेक्षितः अस्ति। तदेव मूलाभासता, प्रिन्सिपल् आफ् दि आरिजिन्। चतुर्थः अस्ति अनुरूपता तत्त्वं, प्रिन्सिपल् आफ् दि कमेन्सुरेट्नेस् इति। अनुरूपता इत्युक्ते मूलस्य छन्दः, भावः, ध्वनिः, अलङ्कारः, श्रुतिमाधुर्यम्, एवं ये ये अंशाः तत्र वर्तन्ते ते सर्वेपि अंशाः अत्रापि भवेयुः, नाम अनुवादे अपि भवेयुः इति आकाङ्क्षा। तत् कदाचित् न सिद्ध्यति चेत् सर्वथा, तर्हि उपायान्तरस्य चिन्तनं करणीयम्। अन्यथा एते सर्वविध अंशाः अपि अनुवादे प्रदर्शिताः भवेयुः। पञ्चमांशः अस्ति परिहारतत्त्वं, प्रिन्सिपल् आफ् दि काम्पेन्सेशन्। एतस्य प्रतिपादनं किमर्थं सः उक्तवान् इत्युक्ते, विविधकारणैः वयं मूलवदेव अनुवादं साधयितुं न शक्नुमः। तत्र संस्कृतिः कदाचित् अवरोधः स्यात्, कदाचित् भाषा एव दुर्बला स्यात्,
नाम मूलभाषायाः अपेक्षया लक्ष्यभाषा दुर्बला स्यात्। एवं बहुविधकारणैः सः अनुवादं कर्तुं न शक्नोति। तदा काचन हानिः भवत्येव, न्यूनता भवत्येव। तादृशी न्यूनता यदि भवति तर्हि तस्य हानिः यः अनुवादं पठति तस्मै भवति। सः मूले यः विषयः अस्ति तद् ज्ञातुं न शक्नोति। तादृशसन्दर्भे तद् निवारणार्थम् अवश्यम् एतेन कदाचित् प्रयत्नः अवश्यं करणीयः। अतः परिहारतत्त्वं नाम यत् सः लास् अनुभूतवान् अस्ति तस्य परिहारः एतेन देयः। कदाचित् समानार्थकपदस्य अभावः अस्ति तर्हि फुट्नोट् मध्ये तेन तस्य किञ्चित् विवरणं देयम्। यथा सः मूलस्य अनुभूतिं प्राप्नोति तथा प्रयत्नः विशेषप्रयासः अवश्यम् अनुवादकेन करणीयः इति पञ्च नियमैः अथवा पञ्च सिद्धान्तैः पोस्ट्गेट् महाशयः अनुवादकेभ्यः मार्गदर्शनं कृतवान्। एतादृशसिद्धान्तानाम् अनुसरणं वयं संस्कृतानुवादकाः अपि वयं कर्तुं शक्नुमः। अतः अनुवादसिद्धान्तः अनुवादशास्त्रम् इदानीं परिपुष्टतया समृद्धं वर्तते। अतः तादृश शास्त्रस्य सहकारेण वयम् अनुवादं कर्तुं समर्थाः। यथा शिक्षाशास्त्रस्य अथवा मनश्शास्त्रेण सह विविधशास्त्राणां सहकारेण वयम् इदानीं संस्कृतं पाठयन्तः स्मः, तथैव अनुवादविषये अपि विद्यमानानां शास्त्राणां विद्यमानानां सिद्धान्तानाम् अनुसरणेन वयम् अवश्यमेव सफलाः भवितुं शक्नुमः। अतः भवद्भ्यः विद्वद्भ्यः सर्वेभ्यः अपि निवेदनमस्ति, मया दत्ते समये कदाचित् समयातिक्रमणमपि स्यात्, क्षन्तव्योऽहं। कतिपय अंशान् भवतां पुरस्तात् अहम् उपस्थापितवान् अस्मि। एतत् केवलम् एवं कर्तुं शक्यते इति उपस्थापनमेव, एतत् उपदेशः नास्ति अथवा आदेशः तु नास्ति एव। एवम् अनुवादशास्त्रस्य सहकारेण वयं साफल्यं प्राप्तुं शक्नुमः इत्येतदेव मम अभिप्रायः। अतः भवद्भ्यः सर्वेभ्यः अहं पुनरपि नमस्कारं विनिवेद्य मम कथनम् अत्र उपसंहरामि। एकेपि प्रश्नान् पृच्छन्ति चेत् यदि अहं समीचीनं समाधानं दातुं शक्नोमि तर्हि एव ददामि, अन्यथा ज्येष्ठाः अत्र बहवः विराजन्ते, ते वदिष्यन्ति। अतः अहमत्र विरमामि। धन्यवादाः। हार्टी कंग्रेचुलेशन्स नंदन भट्ट। सर्वेषां नमस्काराः। या संस्कृत प्रचाराय संस्कृतपरिषदा नैकेषु कार्यक्रमेषु इयं भवति अन्यतमा व्याख्यानमाला। अस्यां व्याख्यानमालापरम्परायाम् अद्यतनं चतुर्थं व्याख्यानं विद्यते, संस्कृतम् अनुवादश्च इत्यंशः। इत्यंशं उदरीकृत्य एतावत्पर्यन्तम् एकघण्टां यावत् व्याख्यानं कृतवन्तः श्रीमन्तः डॉक्टर नन्दनभट्टमहोदयाः एकघण्टां यावत् तत्र अनुवादविषये जायमानाः क्लेशाः, आवश्यकता, अनुवादे तत्र पञ्च तत्त्वानि इत्यादि विषयान् उद्दिश्य अत्यन्तं विस्तृततया एवं स्पष्टतया व्याख्यानं कृतवन्तः एते महाशयाः। तेभ्यः नन्दनभट्टमहोदयेभ्यः अहं संस्कृत अकाडेमी पक्षतः धन्यवादान् वितरामि। एवमेव अस्याः व्याख्यानमालायाः निर्वाहकेभ्यः अस्माकं निदेशकवर्येभ्यः आचार्य नीलकण्ठमहोदयेभ्यः एवं अस्य कार्यक्रमस्य संयोजकेभ्यः डॉक्टर वी सुब्रह्मण्य महोदयेभ्यः अहं धन्यवादान् वितरामि। एवमेव श्रोतृगणाय विद्वद्वरेण्याः सन्ति, एवं उपन्यासकाः, शोधछात्राः सर्वे सन्ति, तेभ्यः सर्वेभ्यः अहं सविनयं धन्यवादान्
विरमामि।